नमस्ते वार्ता संस्कृतं प्रति स्वागतम्। यमत्र अश्वति आदौ प्रमुखाः वार्ताः। लोकतन्त्रप्रक्रियायाः अवमाननं कृत्वा कांग्रेस् दलीयाः अद्य वारद्वयं लोकसभा प्रक्रमान् प्रतिरोधुं कृतवन्तः। विपक्षीयाः प्रधानमन्त्रिणः समीपं कांग्रेस् MP जनानां गमनदृश्यानि बहिर्प्रेष्य भाजपा दलीयाः ముఖ్యమంత్రి గారు సొంత జిల్లాలో దౌర్జన్యము దోపిడీ కిడ్నాప్లు డబ్బులు అంచనాలు ఈ రకంగా అత్యాచారాలు చేస్తా ఉన్నారు. वामप्रशासनकाले सहस्रकोटिरूप्यकाणां लुण्ठनं वाम सहकारिभिः पक्षात् जातमिति वार्तांशः। पिणरायि प्रशासनकाले एवं वन्यलुण्ठनं सञ्जातमिति घोषणा। 280-500-सहस्रकोटिरूप्यकाणां क्रमराहित्यमिति गणना। बृहत् विरामं कृत्वा जनं दृश्यमाध्यमः अपि। अभिनेता जयरामः अपि ईडी निग्रहं प्रति। सुवर्णचोरी प्रकरणे उपस्थितः भवितुं निदेशः उन्निकृष्णन् पोटिना साकं वर्तित एतस्य सम्बन्धे इतोपि स्पष्टता निमित्तं भवेद् परिशोधना। शबरिमला सुवर्णचोरी प्रकरणे पद्मकुमारः अद्यापि निग्रहे एव। एतस्य न्यायविचारणा कालपरिधिं वर्धाप्य कोल्लं विजिलेन्स् न्यायालयः। वासोः जमानत याचिकायां विधिप्रस्तावः श्वः भविष्यति। समये एव गोवर्धनन् जमानतः याचिकां परित्यज्य सर्वोच्च न्यायालयः। विकसितकेरलं दिल्लीं प्रति नीत्वा जनप्रतिनिधयः पर्यटनवेलायां मार्गे प्रतिनिधिमण्डलाय प्रत्येकक्षणे अपि हार्दिकं स्वागतं प्राप्तमस्ति। गौरवकरं प्रत्येकनिमेषमपि प्रेक्षकमण्डलं प्रति आनयनं कारयित्वा जनं वार्तागणमपि। सौदी देशं त्यक्त्वा न गमिष्यति इति वार्तांशम् उदीर्य क्रीडकः क्रिस्टियानो रोनाल्डो अल् नासर् स्वामिना साकं वर्तित एतस्य विवादप्रस्तावस्य समापनमेव अनेन सञ्जातमस्ति। क्लब् कर्मकराणां वेतनांशसम्बन्धी धनस्य वितरणं कृतात् पश्चात् भवति एतस्य अयं कदमः। वार्ताः विस्तरेण। प्रकोपनं विना सेनाविभागानाम् उपरि आक्रमणम् आचरित 4 आतङ्कवादीन् इस्रायेल् सुरक्षादलीयाः मारितवन्तः। रफा इति सीमाप्रान्ते गुप्तवासम् अनुष्ठीयन् आतङ्कवादीन् एव एते मारितवन्तः। अधुनातनकाले अनेके हमास् आतङ्कवादयः देशे अस्मिन् मृत्युमुपगताः सन्ति इत्यतः सेनाविभागोपरि मध्ये मध्ये आतङ्कवादीनाम् आक्रमणं नित्यकर्म इव भवति इस्रायेल् राष्ट्रे अपि। वार्तांशान् प्रति। गतदिने प्रवृत्त आक्रमणे एव आतङ्कचतुष्कं मृतवन्तः। आक्रमणे तद्देशस्थेभ्यः अपि परीक्षतिं प्राप्ताः इत्यस्ति आवेदनांशः। सीमाप्रान्तो टनल् पार्श्वे गुप्तरीत्या उपविश्य एव आतङ्काः आक्रमितवन्तः। रफा प्रान्तो सुरक्षाप्रक्रमे सज्जनस्य भागतया विन्यसितसैनिकानाम् उपरि आसीत् आक्रमः। काले अस्मिन् अनेके हमास् आतङ्कवादयः मृत्युमुपगताः सन्ति। अधुना पूर्णरीत्या हमास् आतङ्कवादीनां निष्कासनं लक्ष्यं करोति सैनिकविभागाः। राष्ट्रान्तरस्थिरसेनाविभागस्य भागतया इण्डोनेशियन् सैनिकान् गासायां विन्यस्तुमपि चिन्तनमस्ति। द्वितीयस्तरे शान्तिचर्चायाः अनुवर्तने काले भवति हमास् आतङ्कवादीनाम् आक्रमाचरणं। राष्ट्रान्तरवार्तादलं जनम्। IS आतङ्कवादी एकः फरीदाबाद कारागारे मारितः। अयोध्या राममन्दिराक्रमणविषये निगूढपरियोजनां विरजन् अब्दुल् रहमानं सः कारागारवासी मारितः इत्यस्ति वार्तांशः। एतस्य मृत्युविषये न्यायविचारणां पञ्जीकरोत् आरक्षकविभागः अपि।
അയോധ്യ രാമമന്ദിരമാക്രമിതും പരിയോജനാമാവിഷ്കൃത രാഷ്ട്രാന്തര സുരക്ഷാ സംസ്ഥാനം आवलिपट्टिकायां वर्तित अब्दुल रहमान इति नाम्नि वर्तित आतङ्कवादी एव मृतः। फरीदाबाद कारागारे सः कारागारवासी अरुण चौधरी एव एतं मारितः। कश्मीरस्थ निम्का कारागारतः अधुनातनकाले एव एतं फरीदाबाद कारागारम् आनीतः। रक्षपुरुषाणां न्यायनिग्रहे वर्तित मृतदेहं पोस्टमार्टं कर्मात् पश्चात् बहिर्प्रदास्यति। एतस्मिन् विषये न्यायप्रक्रमान् पञ्जीकृत्य अन्वेषणम् आरब्धमस्ति। अधिकृताः अधुना गत ऑगस्ट मासे एव राममन्दिरम् आक्रमितुं परियोजनाम् आविष्कृत न्यायविचारणायां जम्मूकश्मीरदेशवासी अब्दुल रहमानं रक्षपुरुषाः न्यायबन्धनम् अकुर्वन्। गुजरात ATS फरीदाबाद आरक्षकाः केन्द्रसंस्थाः च संयुक्तरीत्या एव राजस्थानस्थ पालितः एतं न्यायबन्धनम् अकरोत्। IS अल्खैदा आतङ्कसंस्थया साकम् एतस्य सम्बन्धः वर्तते इति पूर्वमेव अन्वेषणे ज्ञातमासीत्। वार्तादलं जनम् ബംഗ്ലാദേശ് ദേശായ ആരോപിതം അധിശുൽക്കധനം 90% ഇവ ന്യൂനം കാരയിത്വാ സംയുക്ത അമേരിക്കീയ രാഷ്ട്രം സോമവാസരെ പ്രവൃത്ത രാഷ്ട്രദ്വയോः വാണിജ്യ ചർച്ചായാമാसीत् एतदनु निर्णयः पूर्व 70% आसीत् बङ्ग्लादेशस्थ अधिशुल्कधनमपि। एप्रिल् मासे अधितारिफ् घोषितात् पश्चात् बङ्ग्लादेश् अनुवर्तितचर्चाः कृताः आसन्। अस्मात् पश्चादेव शुल्कमुक्तिनिमित्तं तारिफ् 90% इव न्यूनमकारयत्। पुनः गत ऑगस्ट मासे तारिफ् 20% कृतमासीत्। प्रथमं 37% अधितारिफ् एव वङ्गदेशाय कल्पिता। नूतननिर्धारणायाः पश्चात् बङ्ग्लादेशस्थ वस्तूनां कृते अमेरिकाराष्ट्रे विपणी मेलिष्यन्ति इति बङ्ग्लादेश् सर्वकारस्य मुख्य उपदेशकः मुहम्मद यूनुस् सामाजिकमाध्यमे अलिखत्। अमेरिकीयवस्त्राणि उपयुज्य बङ्ग्लादेशे निर्मीयमानवस्त्राणां कृते तारिफ् नास्ति। युवसमितिपक्षस्य कार्याचरणाय एव शुल्कमुक्तिः घोषिता। गुरुवासरे बङ्ग्लादेशे निर्वाचनप्रक्रिया भवेत्। कालेऽस्मिन् भवति नूतन तारिफ् ख्यापना। अमेरिकाराष्ट्रं प्रति बङ्ग्लादेशस्थ वस्तूनां प्रेषणे 80% वस्त्रोत्पन्नवस्तूनि एव। वार्तादलं जनम् विजयचित्रं जननायकसम्बन्धी न्यायप्रक्रमान् परिसमाप्तिं कृत्वा चलनचित्रनिर्मातारः सेन्सर् बोर्ड् पक्षोपरि प्रतिरोधं कृत्वा पञ्जीकृत न्यायविचारणां प्रतिनिवर्तितुम् एतदनु मद्रास् उच्चन्यायालयेन अनुमतिम् अददात्। सेन्सर् बोर्ड् निर्देशप्रक्रमान् पूर्तिं कृत्वा चित्रं शीघ्रमेव प्रेक्षकसदसि आगमिष्यति इत्यस्ति सूचना। चित्रस्य प्रकाशनं त्वरितरीत्या भविष्यति। विधानसभा निर्वाचने तिरुवनन्तपुरस्थ पदनियुक्तिम् उद्धृत्य दक्षिणदलविभागे मतभिन्नतापि रूक्षा सञ्जाता अस्ति। तिरुवनन्तपुरस्थ पदनिमित्तं भवति पूर्वमन्त्री VS शिवकुमारस्य अधुनातन अवकाशवादः। अनधिकृतसम्पत्तिसम्पादनविषये विजिलेन्स् क्लीन् चीट् दत्तात् पश्चात् भवति एतस्य कद्मः। मण्डले के मुरलीधरः अपि गणनायां भवति इत्येव कथनम्। वार्ता संस्कृतम् अत्र सम्पद्यते। अग्रिमवार्ता संस्कृतं श्वः सायं 5:05 अधिकवार्तानां दृश्यानां कृते जनम् TV.com सन्दृश्यतां। शुभं भूयात्।